सर्वेभ्यः नमो नमः। अहम् इदानीम् एकां लघुकथां वदामि। काशीनगरे एकः महान् पण्डितः आसीत्। सः बहुषु शास्त्रेषु पारङ्गतः आसीत्। तस्य समीपे बहु छात्राः अध्ययनं कुर्वन्ति स्म। तस्य ख्यातिः सर्वत्र प्रसृता आसीत्। अतः दूरदूरतः छात्राः आगच्छन्ति स्म। एकदा कश्चन शिष्यः तस्य समीपम् आगतवान्। सः गुरोः नमस्कारं कृत्वा सः पृष्टवान्, भोः अहं भवतः समीपे अध्ययनं कर्तुम् इच्छामि, अतः कृपया मां शिष्यत्वेन स्वीकरोतु इति सः उक्तवान्। किन्तु गुरुः सर्वेषां छात्राणां बुद्धिपरीक्षां कृत्वा एव तान् स्वीकरोति स्म। अतः तस्य अपि बुद्धिपरीक्षां कर्तुं सः एकं प्रश्नं पृष्टवान्। भोः वत्स, देवः कुत्र अस्ति इति पृष्टवान्। तदा शिष्यः उक्तवान्, भगवन् देवः कुत्र नास्ति, सः सर्वव्यापी अस्ति इति प्रश्नरूपेण एव गुरुः पृष्टवान्। एतस्य उत्तरं श्रुत्वा गुरुः अत्यन्तं सन्तुष्टं जातः। सः हर्षेण तम् आलिङ्गितवान्, तम् उक्तवान् अपि, भोः वत्स, भवान् बुद्धिमान् बालकः अस्ति, भवन्तम् अहं शिष्यत्वेन निश्चयेन स्वीकरोमि। सत्यं, देवः सर्वव्यापी अस्ति, सर्वत्र अस्ति इति तम् उक्तवान्, शिष्यत्वेन अङ्गीकृतवान्। तत्रैव उषित्वा विद्याभ्यासं कृतवान्, गुरोः आशीर्वादं प्राप्तवान्। भवन्तः कथाम् अर्थः ज्ञातवन्तः किल? धन्यवादः।